वर्णनम अर्थसंगानम रसानम छंदसामपि मंगलानां चकरतारौ वंदे वाणी विनायको अतुलित बलधामम हेम शैलाभदेहम धनुजवन कृशानम ज्ञानिनाम अग्रगण्यम सकलकुल निदानम वानराणाम अधीशम रघुपति प्रिय भक्तम बातजातम नमामि। किष्किंधा कांड सप्तम सर्ग, वानरों का प्रायोपवेशन और संपाति से भेंट। श्री महादेव उवाच, अथ तत्र समासीन वृक्षचण्डेषु वानराः चिन्तयन्तो विमोहयन्तः सीतामार्गणकर्षितः। तत्रोवाचाङ्गदः कांश्चित् वानरान् वानरर्षव भ्रमतां गहुरेऽस्माकं मासो नूनं गतो भवद् सीता नाधिगता अस्माभिर्न कृतं राजशासनं यदि गच्छाम किष्किन्धां सुग्रीवोऽस्मान् हनिष्यति विशेषतः शत्रुसुतं मां विशाम्य नेष्यति मयि तस्य कुतः प्रीतिरहं रामेणरक्षितः इदानीं रामकार्यं मे न कृतं तन्मिषं भवेत् तस्य मद्धनने नूनं सुग्रीवस्य दुरात्मनः मातृकल्पं भ्रातृभार्यं परमात्मानुभवत्यसौ मातृकल्पं भ्रातृभार्यां पापात्मानुभवत्यसौ न गच्छेयमतः पार्श्वं तस्य वानरपुङ्गवः त्यक्ष्यामि जीवितं चात्र येन केनापि मृत्युना इत्यश्रुनयनं केचित् दृष्ट्वा वानरपुङ्गवः व्यथितः साश्रुनयना युवराजमथा ब्रुवन् किमर्थं तव शोकोत्र वयं ते प्राणरक्षकः भवामोः निवसामोऽत्र गुहायां भयवरजितः। सर्वसौभाग्यसहितं पुरं देवपुरोपमं शनैः परस्परं वाक्यं वदतां मारुतात्मजः श्रुत्वाङ्गदं समालिङ्ग्य प्रोवाच न य कोविदः विचार्यते किमर्थं ते दुर्विचारो न युज्यते राज्ञोऽत्यन्त प्रियस्त्वं हि तारापुत्रोऽति वल्लभ रामस्य लक्ष्मणात् प्रीतिस्त्वयि नित्यं प्रवर्धते अतो न राघवाद् भीतिस्तव राज्ञो विशेषतः अहं तव हिते शक्तो वत्सनान्यं विचारय गुहावासश्च निर्भेद्य इत्युक्तं वानरैस्तु यद् तदेतद् रामबाणानामभेद्यं किं जगत्त्रये एतां दुर्बोधयन्ते ते वानरा वानरर्षव पुत्रधारादिकं त्यक्त्वा कथं स्थास्यन्ति ते त्वया अन्यद् गुह्यतमं वक्षे रहस्यं शृणु मे सुत रामोर्मानसो देवो साक्षान्नारायणो व्यः सीता भगवती माया जन जनसमूहकारिणे लक्ष्मणो भुवनाधार साक्षात् शेष फणीश्वर ब्रह्मण प्रसिताः सर्वे रक्षो गण विनाशने माया मानुषभावेन जाता लोकैक रक्षकः वयं च पार्षदाः सर्वे विष्णुर्वैकुण्ठवासिनः मनुष्यभावसमापन्ने स्वेच्छया परमात्मने वयं वानररूपेण जातास्तशैव मायया वयं तु तपसा पूर्व माराध्य जगतां पतिं तेनैव अनुगृहीता स्मः पार्षदत्वमुपागतः इदानीमपि तस्यैव सेवां कृत्वैव माया पुनर्वैकुण्ठमासाद्य सुखं स्थास्यामहे वयम् इत्यङ्गदमथाश्वास्य गताभिन्नं महाचलं विचिन्वन्तोऽथ शनकैर्जन जानकीं दक्षिणां बुधेः तीरे महेन्द्राक्षिगिरेः पवित्रं पादमाययोः। दृष्ट्वा समुद्रं दुष्पारम् अगाधं भयवर्धनं वानरा भयसन्त्रस्तः किं कुर्म इति वादिनः निषेदुरुदधे स्थिरे सर्वे चिन्ता समन्विताः मन्त्रयामासुरन्योन्यमङ्गदाद्या महाबलः भ्रमतो मे वने मासो गतोऽत्रैव गुहान्तरे न दृष्टो रावणो बाध्य सीता वा जनकात्मजा सुग्रीवस्तिष्णुदण्डोऽस्मान् निहन्त्येव न संशयः सुग्रीव वदतु अस्माकं श्रेयः प्रायोपवेशनम् इति निश्चित्य तत्रैव दर्भा नास्तिर् सर्वतः उपाविवेशुस्तेर्सर्वे मरणे कृतनिश्चयाः एतस्मिन्नन्तरे तत्र महेन्द्रादिगुहान्तरात् निर्गत्य शनकैरागाद् गृध्र पर्वतसन्निभः दृष्ट्वा प्रायोपवेशेन स्थितान् वानरपुङ्गवान् उवाच शनकैर्गृध्र प्राप्तो भक्ष्योऽद्य मे बहो एकैकशः क्रमात् सर्वान् भक्ष्ययामि दिने दिने श्रुत्वा तद्गृध्रवचनं वानरा भीतमानसः भक्ष्यति न सर्वा न सौ गृध्रो न संशयः श्रामकार्यं च न अस्माभिः कृतं किञ्चित् धरीश्वरः सुग्रीवस्यापि च हितं न कृतं स्वात्मनामपि वृथानेन बलं प्राप्ता गच्छामो यमसाधनम् अहो जटायुर्धर्मात्मा रामस्यार्थे मृतः सुधीः मोक्षं प्राप दुरावापं योगिनामुपरि नमः सम्पातिस्तु तदा वाक्यं श्रुत्वा वानरभाषितं केवायुयं मम भ्रातुः कर्णपीयूषसन्निभं जटायुरिति नामाद्य व्याहरन्तः परस्परम् उचितां वो भयं मा भून्मत्तः प्लवगसत्तमः तमुवाचाङ्गदः श्रीमान् मुथितो गृध्रसन्निधौ रामो दाशरथिः श्रीमान् लक्ष्मणेन समन्वितः।
सीतया भार्या असाधं विचार महाबने तस्य सीता हृता साध्वी रावणेन दुरात्मना मृगया मृगते रामे लक्ष्मणे च हृता बलात् राम रामेति क्रोशन्ति श्रुत्वा गिरिधरः प्रतापवान् जटायुर्नाम पक्षिन्द्रो युद्धं कृत्वा सुदारुणं रावणेन हतो वीरो राघवार्थं महाबलः रामेण दग्धो रामस्य सायुज्यमगमत्क्षणात् रामः सुग्रीवम् आसाद्य सख्यं कृत्वा अग्निसाक्षिकं सुग्रीव चोदितो हत्वा बालिनं सुदुरासनानं सुदुरासदं राज्यं ददौ वानराणां सुग्रीवाय महाबलः सुग्रीवः प्रेषयामास सीतायाः परिमार्गणे अस्मान् वानरवृन्दान् वै महासत्त्वान् महाबलः मासा दर्वाङ्निवर्तध्वं चो नो चेत् प्राणान् हरामि वः इत्याज्ञया भ्रमन्तोऽस्मिन् वने गह्वरमध्यगः गतो मासो न जानीमः सीतां वा रावणं च वा मर्तुं प्रायोपविष्टः स स्म स्थिरे लवणवारिधेः यदि जानासि हे पक्षिन् सीतां कथय न शुभाम् अङ्गदस्य वच श्रुत्वा सम्पातिर्हृष्टमानस उवाच मत्प्रियो भ्राता जटा प्रभगेश्वरः बहुवर्षसहस्रान्ते भ्रातृवार्ता सुता मया वाक्साहाय्यं करिष्येऽहं भवतां प्लवे प्लवगेश्वरः भ्रातृसलिलदानाय नयध्वं माञ्जलान्तिकं पश्चात् सर्वं शुभं वक्षे भवतां कार्यसिद्धये तथेति निन्युष्टे तीरं समुद्रस्य विहङ्गमं सोऽपि तत्सलिले स्नात्वा भ्रातुर्दत्त्वा जलाञ्जलिं पुनः स्वस्थानमासाद्य स्थितो नीतो महिर्हरीश्वरैः सम्पाति कथयामास वानरान् परिहर्षयन् लङ्का नाम नगर्यास्ते त्रिकूटगिरिमूर्धनी तत्राशोकवने सीता राक्षसीभिः सुरक्षिता समुद्रमध्ये सा लङ्का सदयोजनदूरतः दृश्यते मे न सन्देहः सीता च परिदृश्यते गृध्रत्वाद् दूरदृष्टिर्मे नात्र संशयितुं जमं शतयोजनविस्तीर्णं समुद्रं यस्तु लङ्घयत् स एव जानकीं दृष्ट्वा पुनरायास्यते ध्रुवम् अहमेव दुरात्मानं रावणं हन्तुमुत्सहे भ्रातुर्हन्तारम् एकाकी किन्तु पक्षविवर्जितः यतध्वमतियत्नेन लङ्घितुं सरितां पतिं ततो हन्तारघुश्रेष्ठो रावणं राक्षसाधिपम् उल्लङ्घ्य सिन्धुं शतयोजनायतं लङ्कां प्रविश्याथ विदेहकन्यकां दृष्ट्वा समाभाष्य च वारिणीं पुनस्तर्तुं समर्थ कथमो विचारयताम् इति श्रीमद् अध्यात्मरामायणे उमामहेश्वर संवादे किष्किन्धाकाण्डे सप्तमः सर्गः। जय श्रीराम। अतुलितबलधामं हेमशैलाभदेहं धनुजकिम्बनकृशानो ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं बात जातं नमामि रघुपतिप्रियभक्तं बात जातं नमामि। जय जय श्रीराम।